हेलो हेलो हाँ सर्वेभ्यो नमः। प्रातस्मरणीयानां दिव्योपयुषां रेवा प्रसाद द्विवेदी महोदयानां श्रद्धांजलित्वेन यत्किंचित् कमपि विषयं स्वीकृत्य विचारं कर्तुं प्राप्तावसरोऽस्मीति धन्यमात्मानं मन्ये। तत्र वस्तुतः फेसबुक लाइव द्वारा मया व्याख्यानं करणीयमिति अचिन्तयित्वा पवर् पायिण्ट् प्रिपेर् कृतमस्ति। अज्ञानवशात् अधुना एव ज्ञातं शेर् कर्तुं न शक्यते फेसबुक लाइव द्वारा इति। अस्तु नाम सर्वेषाम् अनुमत्या प्रारभे आचार्य रेवा प्रसाद द्विवेदी महोदयाः कविप्रवराः विद्वत्तल्लजाः आचार्यश्रेष्ठाः वाग्मिनश्च परमपावने मुक्तिक्षेत्रमिति प्रसिद्धे वाराणसी क्षेत्रे कृतवसतयः तां च पुण्यभुवं निजकर्मक्षेत्रत्वेन समादृत्य कृतसमभ्यर्हणाः दिगन्तविश्रान्तकीर्तयः यशःकायाः महान्तः समुपासितसारस्वताः नैकैः विद्यापीठैः विश्वविद्यालयैः बहुभिः राज्यसर्वकारैः तथा भारतसर्वकारेण च महामहोपाध्यायेत्यादिभिः पुरस्कारैः सभाजिताः। सुहृदः, समेषां सुविदितमेवेदं यदि मे आचार्याः स्वातन्त्र्यसंभावनं कुमारविजय महाकाव्यं सीताचरितम् इत्यादीनां काव्यतल्लजानां रचयितारः स्वयं विपश्चिदमश्चिमाः नैकेषु शास्त्रेषु नदीष्णाः सन्तोपि बहुजनहिताय महतां ग्रन्थरत्नानां सम्पादनं विमर्शात्मकविवेचनं च हिंदी भाषया विधाय कृतवाग्देवीवरिवस्याः तादृशानां महतां विदुषां पाञ्चभौतिकं कळेवरं त्यक्त्वा दिवं पेयुषां समर्हणं तद्दर्शितेनैव तथा कस्यचन शास्त्रविषयस्य परिचिन्तनरूपेण सरस्वती सपर्या विशेषेणैव करणीयम् इति कृत्वा आचार्याणाम् अभिमततमे साहित्यशास्त्रे सर्वे जानन्ति एव अलङ्कारसर्वस्वं शृङ्गारप्रकाशः अभिधावृत्तमातृका रसार्णवसुधाकरः व्यक्तिविवेकः इत्यादीनाम् अनेकेषां साहित्यशास्त्रग्रन्थानां सम्पादकास्ते।
साहित्यशास्त्रे तादृशे साहित्यशास्त्रे यं कमपि अंशं स्वीकृत्य विचारं कर्तुमीहते अयं जनः। तत्र प्रथमं मङ्गलं कृत्वा आरभामहे। नवरसमिलितं केवलं वापुमर्थं परमम् इह मुकुन्दे भक्तियोगं वदन्ति निरुपमसुखसंविद्रूपम् अस्पृष्टदुःखं तमहम् अखिलतुष्ट्यै शास्त्रदृष्ट्या व्यनज्मि। तत्र जनेन अनेन चितः अयं विषयः भवति, रसः सुखस्वरूपो वा उत रसात् सुखं जायते वा इति। तत्र विषयस्य संगतिः प्रदर्शनीया खलु। अत्र रस इति शब्देन नाट्यरसः अथवा काव्यरसः व्यपदिश्यते। नाट्यरसः अथवा काव्यरसः सुखस्वरूप इति आलङ्कारिकसमयः। अतएव आस्वाद्यत्वादेव रसव्यपदेशः तस्य। भग्नावरणा चिदेव रसः इति पण्डितराजजगन्नाथः। नाम चिदेव आनन्द एव सदेव रसः इति, ब्रह्मैव रसः इति। भग्नावरणा चिदेव रसः इति नाम आनन्दस्वरूपत्वं सुखस्वरूपत्वं तैः समर्थितं, सम्यक् प्रदर्शितम्। एवमेव भट्टनायकः ब्रह्मानन्दसहोदरः इति आनन्दरूपत्वं सुखस्वरूपत्वं रसस्य सम्यक् कथयति। एवमादिभिः अभिज्ञोक्तिभिः बहुधा सुविख्यापितमेव एतत् यत् रससुखस्वरूपः इति। परं स न सुखस्वरूपः, रसात् संजायते सुखम् इति केचित् आमनन्ति। के वा ते, किम् अभिप्रेतं तैः इति पश्यामः। अत्र अस्माभिः यथा पूर्वमुक्तं रसशब्देन शृङ्गारादयः काव्यरसाः अथवा नाट्यरसाः विवक्षिताः। सर्वे जानन्ति एव लोकभाषातः काव्यं रस एव भिनत्ति इति। वाक्यं रसात्मकं काव्यमिति प्रसिद्धं काव्यलक्षणं वर्तते विश्वनाथकविराजस्य। भरतेन मुनिना च इदं प्रथमतया नाट्यशास्त्रे रसः नाट्यस्य जीवातुत्वेन निर्दिष्टः। तदनन्तरकालीनैः भामहादिभिः आलङ्कारिकैः रसः गुणेषु वा अन्यत्र वा काव्याङ्गेषु काव्यघटकीभूतेषु अंशेषु अङ्गत्वेन चर्चित एव। यथा आचार्यदण्डी वदति कामं सर्वोऽप्यलङ्कारो रसमर्थे निषिञ्चति, तथापि अग्राम्यतैवेनं भारं वहति भूयसा इति अग्राम्यत्व गुणसन्दर्भे रसं कटाक्षयति। एवमेव आचार्यः भामहः रसवत् दर्शितस्पष्टशृङ्गारादिरसं यथा इति। पुनश्च भामह एव युक्तं लोकस्वभावेन रसश्च विविधैः पृथक् इति। वामनोऽपि काव्यालङ्कारसूत्रवृत्तौ दीप्तरसत्वं कान्तिः इति कथयन् रसमङ्गीकरोति।
महाकाव्यलक्षणेपि सर्गबन्धो महाकाव्यम् इत्यादि लक्षणेपि आचार्यदण्डी अलङ्कृतम् असंक्षिप्तं रसभावनिरन्तरमिति कथयति। एवं रसः यद्यपि भरतादर्वाक्तनैः आचार्यैः स्वेषु ग्रन्थेषु परामृष्टः तथापि काव्यस्य जीवातुभूतत्वेन अथवा नाट्यस्य जीवातुत्वेन न वर्णितः एव। नाट्यशास्त्रे भरतः मुनिः सम्यगेव स्पष्टयति सुस्पष्टं कथयति नाट्यमेव रसः रस एव नाट्यम् इति। षष्ठेऽध्याये रसाध्याये नाट्यशास्त्रस्य मुख्यान् विषयान् नाम्ना निर्दिशति नाट्यसङ्ग्रहः इति। के ते नाट्यसङ्ग्रहाः? रसाभावा ह्यभिनया धर्मी वृत्तिप्रवृत्तयः सिद्धिस्वरास्तथा अतोद्यं गानं रङ्गश्च सङ्ग्रहः इति। तत्र प्रथमं निर्दिष्टः विषयः मुख्यभूतः विषयः रसः। किञ्च रससूत्रम् अभिधास्यन् भरतो मुनिः भूमिकां रचयति। तत्र रसानेव तावदादौ अभिव्याख्यास्यामः इति। कस्मात् कारणात् तत्र पर्यनुयोज्यता भवत्येव प्रथमगणनायां। कस्मात् रसः प्रथमं निर्दिष्टः सङ्ग्रहेषु इति समर्थयितुं भरतो मुनिः अभिधत्ते न हि रसादृते कश्चिदर्थः प्रवर्तते इति। तच्च इदं वाक्यम् अभिनवगुप्तेन अभिनवभारत्यां सामाजिकपक्षतः नटपक्षतः व्याख्यातृपक्षतश्चेति त्रिधा व्याख्यातं वर्तते। सर्वथा रस एव प्रधानः। रसात् ऋते अर्थं प्रयोजनं कथं वा प्रवर्तयेत् नटः इति। अर्थं नाम प्रीतिपुरस्सरा व्युत्पत्तिरेव प्रयोजनं नाट्यस्य इति। तच्च रसद्वारा एव साधयितुं शक्यते नटेन इति रसः सर्वप्रधानः इति। एवं रसे आदृते सामाजिकलोके न कश्चिदर्थः विभावादिः अर्थः प्रविभागेन वर्तते इति बहुधा सम्यक् समर्थितम् अभिनवगुप्तेन अभिनवभारत्यां रस एव नाट्यं नाट्यमेव रसः इति। नाट्यात् समुदायरूपात् रसाः यदि वा नाट्यमेव रसाः रससमुदायो हि नाट्यं न नाट्य एव च रसाः काव्येऽपि इत्यादि बहुत्र कथितम् अभिनवगुप्तेन आचार्येण। किन्तु काव्यस्य जीवातुभूतं तत्त्वं रस एवेति सम्यक् साधितम् आनन्दवर्धनेन आचार्येण ध्वन्यालोके तथा लोचनकारेण अभिनवगुप्तेन तच्च दृढीकृतम्। आनन्दवर्धनः आचार्यः ध्वन्यालोके कथयति काव्यस्यात्मा स एवार्थः तथा च आदिकवेः पुरा क्रौञ्च द्वन्द्व वियोगोत्थः शोकश्लोकत्वमागतः इति। अत्र करुणस्थायी शोक एव अथवा करुणो रस एव रामायणकाव्यत्वेन जातः परिणतः इति। रस एव काव्यस्य आदिकाव्यस्य करुणो रस एव आदिकाव्यस्य जीवातुः इति। न केवलम् आदिकविर्भवति वाल्मीकिः किन्तु आद्यः काव्यशास्त्रकर्तापि वाल्मीकिः इति सूचयति आनन्दवर्धनः। तच्च उपबृंहयति अभिनवगुप्तः लोचने
अभिनवगुप्तः कथयति काव्यस्यात्मा स एव अर्थः इत्युक्ते प्रक्रान्तः प्रतीयमानमात्रम् अर्थः तथापि अत्र काव्यस्यात्मा इति रसध्वनिरेव विवक्षितः इति सम्यक् विशदीकरोति विवृणोति अभिनवगुप्तः लोचने स एव इति प्रतीयमानमात्रेऽपि प्रक्रान्ते तृतीय एव रसध्वनिः इति मन्तव्यम् एवम् आदिकविरेव रससम्प्रदायप्रवर्तकः इत्यपि वक्तुं शक्यते काव्ये विचार्यमाणे काव्यविषये विचार्यमाणे वस्तुतः शोकश्लोकत्वमागतः इति त्रिधा अभिहितः त्रिधा इति न त्रिः अभिहितः साहित्ये साहित्यशास्त्रे च इदं प्रथमतया वाल्मीकिना श्लोको भवतु नान्यथा इति शोकश्लोकत्वमागतः इति कथितं तदनन्तरम् आनन्दवर्धनेन ततः प्रागेव कालिदासेन महाकविना तामभ्यगच्छद् रुदितानुसारी कविः कुशेध्माहरणाय यातः निषादविद्भण्डजदर्शनोत्थः श्लोकत्वमापद्यत यस्य शोकः इति त्रिः उद्घुष्टः भवति अत्र रसः सुखस्वरूपो वा न वा इति एव अस्माकं विषयः किल तत्र सर्वैः रससुखस्वरूपः इति उक्तः इति प्रथमं सूचितं तत् कथमिति किञ्चिदिव रसस्वरूपं पश्यामः यदुक्तं पूर्वैराचार्यैः रसमधिकृत्य इति तत्र भरतात् मुनेः प्रभृति सर्वे एव काव्यशास्त्र प्रवर्तकाः आचार्याः ऐकमत्या वदन्ति स्थायी भावः एव रसतां नीयते इति आस्वाद्यत्वात् रसः इति कथ्यते इति विभावानुभाव व्यभिचार संयोगाद् रसनिष्पत्तिः इति प्रसिद्धं सूत्रं वर्तते भरतमुनेः तत्र संग्रहश्लोके एवं विवृतमर्थं संगृह्णाति भरतो मुनिः भाव अभिनय संबद्धान् स्थायी भावान् तथा बुधाः आस्वादयन्ति मनसा तस्मात् नाट्यरसाः स्मृताः इति स्थायी भावान् आस्वादयन्ति तस्मात् नाट्यरसाः स्मृताः इति इत्युक्ते स्थायिनः एव रसतां नीयन्ते इति पुनश्च तत्रैव यथा हि नानाव्यञ्जनसंस्कृतमन्नं भुञ्जाना रसान् आस्वादयन्ति सुमनसः पुरुषाः हरिषादींश्च अधिगच्छन्ति तथा नानाभिनयव्यञ्जितान् वागङ्गसत्त्वोपेतान् स्थायिभावान् आस्वादयन्ति सुमनसः प्रेक्षकाः हरिषादींश्च अधिगच्छन्ति तस्मात् नाट्यरसाः इत्यभिव्याख्याताः इति भरतो मुनिः कथयति किञ्च कः पदार्थः इति पृष्ट्वा रस्यते आस्वाद्यते इति रसः इति स्थायिनः भावस्यैव रसता इति एकः अंशः अपरश्च रसः सुखस्वरूपः आस्वादरूपः इति प्रथितस्य अस्य रससूत्रस्य बहुभिराचार्यैः बहुधा व्याख्या विहिता वर्तते प्रसिद्धाः चत्वारो वादाः रससूत्रमधिकृत्य सर्वे जानन्ति एव तत्र उपचितिवादः प्रस्तुतः भट्टलोल्लटेन श्रीशङ्कुकेन अनुमितिवादः भट्टनायकेन भुक्तिवादः अभिनवगुप्तेन च अभिव्यक्तिवादः इति सर्वेष्वपि एषु रससूत्रव्याख्याप्रकारेषु स्थायी एव रसतामेति इति सर्वैः समादृतमेव लोल्लटो वदति उपचितस्थायी रसः श्रीशङ्कुको वदति अनुकर्तृस्थत्वेन सहतेन अनुमीयमानः स्थायी भावः रसः इति अनुकर्ता च नटश्च
अनुकार्यगतम् अभिनयति, अनुकार्यगतं स्थायिनं भावम् अभिनयति इति। तत्रापि स्थायिनो भावस्य अनुमितिरेव रसः उत वा अनुमीयमानः स्थायी भाव एव रसः इति। एवमेव भट्टनायकोऽपि स्थायिनो भावस्य भुक्तिरसः अथवा भुज्यमानस्थायीरसः इति। एवमेव अभिनवगुप्तेनापि व्यक्तस्सतैर्विभावाद्यै स्थायी भावो रसस्मृतः इति काव्यप्रकाशकारः अभिनवगुप्तमतं सम्यक् अनुवदति। आनीयमानस्वाद्यत्वं स्थायी भावो रसस्मृतः इति दशरूपककारोऽपि यश्च व्यञ्जनां निशितं खण्डयति। किन्तु अत्र अस्मिन् विषये स्थायी भाव एव रसतां नीयते इत्यस्मिन् अंशे न कस्यापि वैमत्यम्। रसतरङ्गिण्यां भानुदत्तः वदति विभावानुभाव सात्विक व्यभिचारि भावैरुपनीयमानः परिपूर्णः स्थायी भावः रस्यमानो रसः इति। नाट्यदर्पणकारः वदति स्थायी भावः श्रितोत्कर्षः विभावव्यभिचारिभिः स्पष्टानुभवनिश्चयः सुखदुःखात्मको रसः। अस्मिन् अंशे किञ्चित् वैमत्यमस्ति। तस्मिन् अंशे सुखस्वरूपः सुखैकरूपः रसः इति न वदति, सुखदुःखस्वरूपः इति। तत्र विभावादिभिः स्थायी अभिव्यज्यते अनुमीयते वा, तत्र विभावादयः के इति किञ्चिदिव भगवद्भक्तिरसायनमिति प्रसिद्धः कश्चन ग्रन्थः वर्तते, रसशास्त्रविषयः। स च अद्वैतिमूर्धन्येन मधुसूदनसरस्वतीयतिना प्रणीतः। तस्य च पौल्पाक्करदिवाकरं नम्बूदिरिप्पाड् इति केनचन केरलेन विदुषा किञ्चिद्व्याख्या इति नाम तस्याः व्याख्यायाः व्याख्यायिका रचिता। तस्यां व्याख्याता वदति विभावयन्ति स्थायिनं रसास्वादाङ्कुरयोग्यताम् आपादयन्ति इति विभावाः, तमेव स्थायिनम् अनुभावयन्ति प्रकटीकुर्वन्ति इत्यनुभावाः, तमेव विशेषेण पोषकतया अभितः सर्वाङ्गेषु सर्वाङ्गव्यापितया च काव्ये चारयन्ति मुहुर्मुहुः अभिव्यञ्जयन्ति इति विभिचारिणः इति। किम् एतावता किम् अस्माभिः कथयितुं यत्यते रससुखस्वरूप इति, स्थायी एव रसः इति कश्चन अंशः, रससुखस्वरूप इति। पुनः काश्चन पङ्क्तीः प्रदर्शयितुम् उत्सहे भट्टनायको वदति परब्रह्मास्वादसविधेन भोगेन परं भुज्यते रसः इति। परब्रह्मास्वादसविधः इति नाम आनन्दस्वरूपः इत्येव। महिमभट्टः ध्वनिखण्डनपरं ग्रन्थं यः रचितवान् सोऽपि सुखांशं न खण्डयति। काव्यानुमानं लौकिकाद्भिद्यते चमत्कारकारित्वात् इति तस्य दृढः सम्मतः अभिमतः पक्षः। चमत्कारकारित्वं काव्ये अस्ति इति, तेन प्रयोजनेनैव ध्वनित्वोपचारः। वस्तुतः ध्वनिर्नास्ति काव्ये, अनुमानमेव अस्ति, किन्तु अनुमापक अनुमेयोः सहभावः नास्ति, क्रमभाव एव न अस्ति, किन्तु सहभावः अस्तीव भातीति कृत्वा औपचारिकः प्रयोगः भवितुमर्हति काव्ये ध्वनिः इति। एवं चेत् लक्षणायाः प्रयोजनं किम् इति पृष्टे सहृदय चमत्कार एव प्रयोजनम् इति सम्यक् समर्थितं महिमभट्टेन। एवमेव श्रीशङ्कुकः किं कथयति, काव्यानुमानं
लोकानुमानात् अथवा नाट्यानुमानं लोकानुमानात् भिद्यते इति सम्यक् सौन्दर्यबलात् रसनीयत्वेन अन्यानुमीयमानविलक्षणः इति काव्यप्रकाशकारः मम्मटभट्टाचार्यः श्रीमगुप्ताचार्यश्च बहुत्र सम्यक् कण्ठतो वदति रससुखस्वरूप इति। अस्मन्मते तु संवेदनमेव आनन्दघनम् आस्वाद्यते, तत्र का दुःखशङ्का, केवलं तस्यैव चित्रता करणे रतिशोकादिवासना व्यापारस्तदुद्बोधने च अभिनयादिव्यापारः इत्येकत्र। अन्यत्र च आनन्दसारता सर्वरसानाम्। पुनरन्यत्र सर्वेषां सामाजिकानाम् एकघनविश्रान्तिः सुतरां रसपरिपोषाय, तत्र सर्वेऽमी सुखप्रधानाः। सर्वे अमी नाम सर्वे स्थायिभावाः, स्थायिनो भावाः सुखप्रधानाः। स्वसंवित् चर्वणरूपस्य एकघनस्य आनन्दसारत्वात् इति। एवं स्थिते कश्चन पक्षः, वैमत्यसूचकः पक्षः पण्डितराजेन जगन्नाथेन स्वीये रसगङ्गाधरग्रन्थे अभिहितः। तत्र रसगङ्गाधरे रससूत्रव्याख्यानावसरे प्रथमम् अभिनवगुप्तसम्मतं रससूत्रव्याख्यानम् अनूद्य, तदनन्तरं भट्टनायकाभिमतं व्याख्यानं च अनूद्य, ततः नव्यास्तु इति कश्चन पक्षः, रससूत्रव्याख्यानभेदः पक्षः प्रस्तूयते पण्डितराजेन जगन्नाथेन। तत्र सम्यक् उक्तं तैः नव्यैः रसो न सुखस्वरूपः, रसात् सुखं संजायते इति। कथं न इमान्येव वचांसि। ग्रन्थपङ्क्तिः एवं वर्तते, स्वोत्तरभाविना लोकोत्तराह्लादेन भेद अग्रहात् सुखपदव्यपदेश्यो भवति इति। तत्र कुतुकाः केचन अंशाः सन्ति नव्यानां रससूत्रव्याख्याने। ते वदन्ति सहृदये विद्यमानः भावना आख्यः धर्मः निरन्तरानुसन्धाने या शक्तिः सहृदये आराध्यते सः शक्तिविशेषः, भावनाख्यः शक्तिविशेषः दोषः इति। तेन च यथा चाकचक्यदोषेण शुक्तिकाशकलम् अवच्छाद्यते अज्ञानेन, रजतत्वञ्च आरोप्यते इति अद्वैतिनो वदन्ति, तथैव अत्र सहृदयगतेन भावनाविशेषरूपेण दोषेण किं भवति, कल्पितदुष्यन्तत्वेन अपच्छाद्यते सहृदयात्मा। तस्मिन् सहृदयात्मनि अनिर्वचनीयः साक्षिभास्यः शकुन्तलादिविषयकः रत्यादिः स्थायी भावः उत्पद्यते। यथा अज्ञानावच्छिन्ने शुक्तिकाशकले अनिर्वचनीयः रजतखण्डः समुत्पद्यते, साक्षिभास्यः अनिर्वचनीयः रजतखण्डः समुत्पद्यते, तथा अत्रापि रत्याख्यः स्थायी भावः दुष्यन्तत्वावच्छादिते सहृदयात्मनि समुत्पाद्यते, स एव रसः इति ते कथयन्ति। किञ्च ते कथयन्ति, अनन्तरक्षणे सुखं जायते तस्माद् रसात्। एवमस्ति पङ्क्तिः रसगङ्गाधरग्रन्थे। सम्यक् शनैः पठामि। काव्ये नाट्ये च कविना नटेन च प्रकाशितेषु विभावादिषु व्यञ्जनाव्यापारेण दुष्यन्तादौ शकुन्तलादिरतौ गृहीतायाम् अनन्तरं
च सहृदय उल्लासितस्य भावनाविशेषरूपस्य दोषस्य महिम्ना कल्पितदुष्यन्तत्व अवच्छादिते स्वात्मनि अज्ञानावच्छिन्ने शुक्तिकाशकले इव रजतखण्डः समुत्पद्यमानः अनिर्वचनीयः साक्षिभास्य शकुन्तलादिविषयकरत्यादिरेव रसः अयं च कार्यो दोषविशेषस्य नाश्यश्च तन्नाशस्य स्वोत्तरभाविना लोकोत्तर आह्लादेन भेदाग्रहात् सुखपदव्यपदेश्यो भवति स्वपूर्वोपस्थितेन रत्यादिना तदग्रहात् तद्रतित्वेन अध्यवसानाद्वा व्यङ्ग्यो वर्णनीयश्च उच्यते इति। किं कथयन्ति एते? विभावादयः काव्यार्थाः कविना नटेन वा प्रकाश्यन्ते। तदनन्तरं व्यञ्जनाव्यापारेण कथापात्रगतः स्थायी भावः गृह्यते सहृदयेन। व्यञ्जनाव्यापारेण दुष्यन्तादौ शकुन्तलादिरतौ गृहीतायाम्। तदनन्तरं किं भवति? अयं सहृदयः भवति किल, तस्मिन् सहृदयत्वमस्ति। तेन सहृदयत्वेन उल्लासितस्य भावनाविशेषरूपस्य नाम धारावाहिकत्वेन काव्यार्थमात्रं चिन्तयितुं शीलमेव भावना इत्युच्यते। भावनाविशेषरूपस्य दोषस्य महिम्ना कल्पितदुष्यन्तत्वावच्छादिते स्वात्मनि नाम दुष्यन्तत्वं सहृदयात्मानं छादयति, अपच्छादयति। कीदृशं दुष्यन्तत्वं? दुष्यन्तः अस्ति वा? नास्ति इति वक्तुं न शक्यते। नास्ति वा? अस्ति इति वक्तुं न शक्यते। तेन सदसद्विलक्षणतया निर्वचन अनर्हः भवति स धर्मः, दुष्यन्तत्वम् इति धर्मः। तेन कल्पितेन दुष्यन्तत्वेन अवच्छादितः भवति सहृदयस्य आत्मा। तत्र सहृदयात्मनि शकुन्तलादिविषयकः रत्यादिः स्थायी भावः समुत्पद्यते। कथम् इति चेत् यथा अज्ञानावच्छिन्ने शुक्तिकाशकले रजतखण्डः अनिर्वचनीयः कश्चन समुत्पद्यते तथा। अनिर्वचनीयः नाम रजतमस्ति वा तत्र इति पृष्टे नास्ति इति वक्तुं न शक्यते। नास्ति वा इति पृष्टे अस्ति इति वक्तुं न शक्यते। यदा रजतत्वप्रकारकभ्रमः आसीत् तदानीं रजतत्वमस्ति एव, चाकचिक्यमस्ति एव, तेनैव रजतभ्रमः आगतः। तेन रजतं सर्वथा नास्ति इति वक्तुं न शक्यते। किन्तु यदा नेदं रजतम् इयं शुक्तिका इति प्रमा जाता तदानीं रजतं नास्ति एव। तेन अस्ति इति वा नास्ति इति वा वक्तुमशक्यतया निर्वक्तुम् अशक्यः अनिर्वचनीयः भवति सः रजतखण्डः। एवं सहृदयात्मनि दुष्यन्तत्वेन अवच्छादिते सहृदयात्मनि शकुन्तलादिविषयकः अनिर्वचनीयः रत्यादिः स्थायी भावः समुत्पद्यते। स च साक्षिभास्यः इति। साक्षिभास्यः नाम साक्षादात्मभास्यः। तत्र अंतःकरणं वा बहिःकरणानि वा न सन्ति विषयं ग्रहीतुम्। आत्मनैव प्रकाश्यन्ते। साक्षिभास्यत्वं नाम अद्वैतवेदान्तिभिः उच्यते। रङ्गरजते स्वप्नतरगे वा यथा बाह्यवस्तूनां बाह्यपदार्थानां प्रत्यक्षः भवति तथा न भवति। बाह्यपदार्थानां प्रत्यक्षः कीदृशो भवति? तत्र प्रक्रिया वर्तते। तैजसमन्तःकरणं द्रवरूपेण बहिरागच्छति, वस्त्वाकारेण परिणमते। तस्यां वृत्तौ, तस्य च वृत्तिः इति नाम तस्यां वृत्तौ चैतन्य प्रतिबिम्बनात् ज्ञानं भवति, वस्तुज्ञानं भवति, पदार्थज्ञानं भवति इति। वस्तुतः अत्र रजतं नास्ति, अथवा स्वप्नतुरगे
तुरगः नास्त्येव, बहिः तुरगः नास्त्येव। तत्र अन्तःकरणधर्माणां साक्षिभास्यत्वम् अभ्युपगम्यते अद्वैतिभिः। एवमेव अत्र समुत्पद्यमानः शकुन्तलादिविषयकः रत्यादिरपि साक्षिभास्यः अनिर्वचनीयश्च इति तैरुच्यते। किञ्च तदनन्तरं किं वदन्ति ते नव्याः, वस्तुतः रसः न सुखस्वरूपः, रसस्य उत्पत्त्यनन्तरक्षणे लोकोत्तरः आह्लादः जायते, तयोः मिथः भेदम् अगृहीत्वा अज्ञात्वा ये भेदं न जानन्ति, भेदम् अजानानाः रसं सुखपदव्यपदेश्यं वर्णयन्ति। स्वोत्तरभाविना लोकोत्तर आह्लादेन भेद अग्रहात् सुखपदव्यपदेश्यो भवति रसः, वस्तुतः न सुखस्वरूपः इति। स्वपूर्वोवस्थितेन रत्यादिना तदग्रहात् तद्रतित्वेन अध्यवसानाद्वा व्यङ्ग्यो वर्णनीयश्च उच्यते इति। नाम रसः न व्यङ्ग्यः न वा वर्णनीयः। रसात् पूर्वस्मिन् क्षणे यो रत्यादिः पात्रगतः दुष्यन्तगतः रत्यादिः दुष्यन्तादिगतः रत्यादिः आसीत्, सः व्यङ्ग्यः वर्णनीयश्च। किन्तु रसतां यो रत्यादिः अनिर्वचनीयः साक्षिभास्यः दुष्यन्तत्वावच्छाद्यते सहृदयात्मनि समुत्पन्नः, सः न व्यङ्ग्यः वर्णनीयश्च इति। एवं तयोः द्वयोः स्थायिनोः भेदम् अजानानेन रसः व्यङ्ग्यः वर्णनीयश्च इत्युच्यते इति ते वदन्ति। कथम् एते एव वदन्ति, रसो न सुखस्वरूपः, रसो न व्यञ्जनव्यापारगम्यः इति। अपूर्वः अयम् अंशः कुतो लब्धः इति द्रष्टव्यम्। किञ्च अद्वैतवेदान्तगताः केचन कल्पाः स्वीक्रियन्ते, यथा अस्माभिर्दृष्टं साक्षिभास्यत्वम् इति, अनिर्वचनीयत्वम् इति, शक्तिरजतोदाहरणं स्वीकृतं। किञ्च साधारणीकरणम् एतेषां पक्षे नावश्यकम्। किमर्थं साधारणीकरणं स्वीक्रियते सर्वैः नाम भट्टनायकेन अभिनवगुप्तेन च इति पृष्टे, कथं स्थायिनो भावस्य आनन्द अनुभवः इति पृष्टे किन्निष्ठस्थायी इति चिन्ता आगच्छत्येव। तत्र बहवः प्राचीनाः आचार्याः आलङ्कारिकाः बहुधा कथयन्ति। भट्टलोल्लटः कथयति, मुख्यया वृत्त्या अनुकार्यगतः रत्यादिः स्थायी भावः इति। श्रीशङ्कुको वदति, अनुकर्त्रा अनुक्रियमाणः नाम नटेन अनुक्रियमाणः सामाजिकेन अनुकर्तृस्थत्वेन अनुमीयमानः स्थायी इति। भट्टनायकः महता सन्दर्भेन रसप्रतीतिं खण्डयति, रसो न प्रतीयते। कस्मात् इति पृष्टे, परगतत्वेन प्रतीतौ अनास्वाद्यो भवति रसः। यस्य कस्यचन जनस्य स्थायी इति चिन्तायां कथं वा आस्वाद्यते, तेन अनास्वाद्यत्वं। स्वगतत्वेन प्रतीतिश्च दुर्घटा इति। कथं वा सीताविषयकः रतिः मम भवेत्, सीता तावत् देवी भवति, अथवा हनूमति यः उत्साहः, या समुद्रलङ्घनादि आदिः शक्तिः वर्तते, सा अस्मिन् मयि कथं भवेत् इति तत्र बहुधा व्याख्यान महता सन्दर्भेण खण्ड्यते, रसः प्रतीयते इति पक्षः भट्टनायकेन। अभिनवगुप्तः कथयति, वस्तुतः स्थायी भावः न वा पात्रगतः नोतनडगतः, किन्तु सामाजिकगतः। वस्तुतः अनादिकालादारभ्य वासनारूपेण सामाजिके विद्यमानः स्थायी भावः अभिव्यज्यते अधुना इति। एवमेव
आस्वाद्यत्वं भवति। वस्तुतः निज संवित् निजानन्दानुभवः एव रसत्वेन अनुभूयते सहृदयेन इति अभिनवोक्तः कथयति। अस्मिन् पक्षे नव्यपक्षे साधारणीकरणं न आवश्यकं। कस्मात् इत्युक्ते सहृदयः दुष्यन्तीभूतः, दुष्यन्तत्वेन अवच्छादितः सहृदयः, तेन साधारणीकरणस्य आवश्यकता नास्ति। सम्यक् आस्वादयितुं शक्यते सहृदयेन शकुन्तलाविषयकः रसः। अत्र विषये बहु चिन्तनीयं वर्तते, बहु चिन्तितं वर्तते। बहवः पक्षाः विद्यन्ते। भरतो मुनिः पात्रगतः रसः, नटगतः रसः, कविगतः रसः, प्रप्रथमं पात्रगतः, तदनन्तरं कविगतः, तदनन्तरं नटगतः, तदनन्तरं सामाजिकगतश्च इति सर्वान् पक्षान् अङ्गीकरोति इति चिन्तयितुं शक्यते। न भावहीनोऽस्ति रसो न भावो रसवर्जितः, परस्परकृता सिद्धिः तयोरभिनये भवेत्। व्यञ्जन औषधि संयोगो यथान्नं स्वादुतान् नयेत्, एवं भावा रसाश्चैव भावयन्ति परस्परम् इत्यादिषु ग्रन्थसन्दर्भेषु एवमेव चिन्तयितुं शक्यते। एवमेव अमुं पक्षमादृत्यैव व्याख्यानं कर्तुं शक्यते। एवमेव भट्टतौतः किं कथयति? नायकस्य कवेः श्रोतुः समानः अनुभवः इति। सङ्गीतरत्नाकरे शार्ङ्गदेव कथयति, वस्तुतः नटः न रसम् आस्वादयति, नटे रसो नास्ति, नटस्य स्थायीभावस्य आस्वादः नटे नास्ति। शान्तरसस्य नाट्ये रसत्वं खण्ड्यते कैश्चित्, तान् खण्डयन् सङ्गीतरत्नाकरकारः वदति तदचारु, यतः कञ्चिन्न रसं स्वदते नटः, सामाजिकास्तु लिहते रसान्, पात्रं नटो मतः इति। वस्तुतः अयं पक्षः, अयं रसो न सुखस्वरूपः, रसात् सुखं सञ्जायते इति नव्यैः उच्यते किल। कुतो लब्धो अयम् आशयः इति सञ्चिन्त्यमाने भगवद्भक्तिरसायने मधुसूदनसरस्वती विरचिते अयं कल्पः दृश्यते। तत्र पक्षद्वयमस्ति। तत्र नाम भगवद्भक्तिरसायनग्रन्थे पक्षद्वयमस्ति। कस्मिन् विषये? रसस्य विषये। को नाम रसः इति विषये। एकः पक्षः रसः उत्तमसुखस्वरूपः इति, स एव सिद्धान्तपक्षः इति दिवाकरन् नम्बूदिरिपाडु वदति। परश्च पक्षः रसः अनन्तरक्षणे उत्तमं सुखम् अभिव्यनक्ति इति। पश्यन्तु, कारिकाद्वयं पठ्यते अधुना मया। भावत्रितय संसृष्टस्थायि भावावगाहिनी समूहालम्बनात्मयिका जायते सात्विकी मतिः, सा अनन्तरक्षणे अवश्यं व्यनक्ति सुखमुत्तमं तद्रसः। केचिदाचार्याः तामेव तु रसं विदुः इति। किमुच्यते? एतेषां मते विभावादयः त्रयः समुच्चिताः सम्मिलिताः सहृदयगतं स्थायिनम् उद्बोधयन्ति। एतेषां मते स्थायिनः द्विविधाः, लौकिकाः अलौकिकाश्चेति। लौकिकाः स्थायिनः पात्रगताः काव्यार्थगताः, बोद्धव्यगताः। अलौकिकाः स्थायिनः बोद्धृगताः सहृदयगताः। सहृदयगतान् स्थायिनो भावान् विभावादयः समुच्चित्य सम्भूय उद्बोधयन्ति इति। तदनन्तरं भावत्रितय संसृष्ट स्थायि भावावगाहिनी समूहालम्बनात्मा एका मतिः सात्विकी मतिः जायते। नाम सत्वात्मकम् अथवा
उद्रिक्तसत्त्वं किञ्चन ज्ञानं समूहालम्बनात्मकं ज्ञानं भवति सहृदयस्य। कीदृशं तत् ज्ञानं? तत्र के विषयाः? भावत्रितयं स्थायी भावश्च इति। सा मतिः तद् ज्ञानम् अनन्तरक्षणे उत्तमं सुखं व्यनक्ति। तत् सुखमेव रसः इति कश्चन पक्षः। केचित् अपरे मन्यन्ते, केचित् आचार्याः तामेव तु रसं विदुः। नाम या सात्विकी मतिः, समूहालम्बनात्मिका मतिः, भावत्रते संसृष्टस्थायी भावावगाहिनी मतिः पूर्वमुक्ता, तां मतिं तत् समूहालम्बनात्मकं ज्ञानं रसः इति विदुः। तां मतिं रसं विदुः। अस्मिन् पक्षे रसात् अनन्तरक्षणे उत्तमं सुखं सञ्जायते इति द्रष्टुं शक्यते। अत्र एते वदन्ति द्विधा स्थायिनः भवन्ति इति मया उक्तं किल। लौकिकाः अलौकिकाश्चेति द्विधा स्थायिनः। काव्यार्थनिष्ठाः रत्याद्याः स्थायिनः सन्ति लौकिकाः। तद्बोध्यनिष्ठास्त्वपरे तत्समा अपि अलौकिकाः। बोध्यनिष्ठा यथा स्वन्ते सुखदुःखादिहेतवः काव्यार्थगताः रत्यादिनः स्थायी भावाः, स्थायिनो भावाः तान् भावान् जनयन्ति। नाम शोकः दुःखं जनयति, रतिः सुखं जनयति। किन्तु बोध्यनिष्ठास्तु सर्वेपि, नाम सहृदयनिष्ठाः सर्वेपि स्थायिनः भावाः सुखमात्रैकहेतवः, सुखमात्रं जनयन्ति इति। अतः न करुणादीनां रसत्वं प्रतिहन्यते भावानां बोध्यनिष्ठानां दुःखाहेतुत्वनिश्चयात्। सहृदयनिष्ठाः अलौकिकाः स्थायिनः भावाः सुखमात्रं जनयन्ति, दुःख अहेतवः ते इति। तत्र किञ्चिदिव भगवद्भक्तिरसायनग्रन्थं किञ्चिदिव तस्य स्वरूपं विवृणोमि। ग्रन्थे त्रयः उल्लासाः सन्ति। प्रथमस्मिन् उल्लासे भक्तिसामान्यनिरूपणं क्रियते, द्वितीये च भक्तिविशेषलक्षणं, तृतीये च भक्तिरसप्रतिपादनमिति। अत्र परमानन्दस्वरूपो भगवान् मनोगत एव रसः इति यतीन्द्राणां पक्षः। किञ्च भक्तिर्न भावः किन्तु रसः इति। नाम भक्तेः रसत्वं खण्डिते सर्वैः प्राक्तनैः आचार्यैः। रसङ्गाधरकारो वदति, भरतमुनौ भक्तिः मदीया भक्तिः मां किं प्रतिबध्नाति इति। वस्तुतः मम हृत् वदति, मम मनो वदति भक्तिः रस एवेति, किन्तु भरतमुनौ या भक्तिः मम वर्तते सा मां प्रतिबध्नाति स्पष्टं कथयितुमिति। अत्र यतीन्द्राः मधुसूदनसरस्वती यतयः कथयन्ति भक्तिर्न भावः किन्तु रसः। वस्तुतः स एव एकः परिपूर्णरसः, स प्रकृतिरसः। अन्ये सर्वे रसाः विकाराः। काव्यार्थगताः सहृदयगताश्चेति द्विधा स्थायिनो भवन्ति अस्माभिरुक्तं पूर्वे लौकिकाः इति। अस्तु, एवं कथयन्ति यतीन्द्राः, परिपूर्णरसा क्षुद्ररसेभ्यो भगवद्रतिः खद्योतेभ्यैव आदित्यप्रभेव बलवत्तरा इति। किञ्चिदिव सर्वेषां विदितमेव विदितचरमेव स्यात्, किन्तु कथनीयम् इति कृत्वा मधुसूदनसरस्वती यतीनधिकृत्य किञ्चिदिव कथ्यते। अद्वैतवेदान्ते सुविख्यातस्य वादग्रन्थस्य अद्वैतसिद्ध्याख्यातस्य सिद्ध्याख्यस्य कर्तारः अद्वैतिमूर्धन्याः ते, परं परमभक्ताः कृष्णे। तदेतत् चित्रं भाति। अद्वैतिनस्तावत् जीवात्मनोः ऐक्यमेव अद्वैतस्य हृदयमिति वदन्ति,
तत्र द्वैतभावः नास्ति कथं वा भक्तिः भक्ताः किं कथयन्ति वर्तितव्यं समिच्छद्भ्य भक्तवत् न तु कृष्णवत् इत्येवं भक्तिशास्त्राणां तात्पर्यस्य विनिर्णयः उज्ज्वलनीलमणि पङ्क्तिः किमिति वर्तितव्यं समिच्छद्भिः भक्तवत् न तु कृष्णवत् इत्येवं भक्तिशास्त्राणां तात्पर्यस्य विनिर्णयः इति एते यतीन्द्राः अद्वैतसिद्धिग्रन्थे एवं कृष्णं प्रार्थयन्ति भगवन्तं सगुणं सगुणेश्वरं भगवन्तं कृष्णं वंशीविभूषितकरात् नवनीरदाभात् पीताम्बरात् अरुणबिम्बफलोधरोष्ठात् पूर्णेन्दुसुन्दरमुखात् अरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने तदीयत्वेन प्रसिद्धौ द्वौ श्लोकौ शृणुत अद्वैतवीथीपथिकैरुपास्याः स्वाराज्यसिंहासनलब्धदीक्षाः शठेन केनापि वयं हठेन दासीकृताः गोपवधूविटेन पुनः एकवारं पठामि अद्वैतवीथीपथिकैरुपास्याः स्वाराज्यसिंहासनलब्धदीक्षाः शठेन केनापि वयं हठेन दासीकृताः गोपवधूविटेन अन्यस्य श्लोकः अयमस्ति मायातपन्थाः पथि भीमरथ्याः दिगम्बरः कोऽपि तमालनीलः विन्यस्तहस्तोऽपि नितम्बबिम्बे धूर्तः समाकर्षति चित्तवृत्तिम् अत्र समयः कालांशः कालः दुरतिक्रमः किल अव्यक्तरम्भाः भवति धावति धावत्येव तेन नव्यमते भगवद्भक्तिरसायने च यौ समानौ अंशौ भवतः तौ किञ्चिदेव पुनः अपि वदामि रसो न सुखस्वरूपः रसोत्तरक्षणे सुखं जायते इति केचित् पक्षे भगवद्भक्तिरसायने स एव पक्षः दृश्यते रसगङ्गाधरे रसो न व्यङ्ग्यः इति व्यञ्जनाव्यापारेण स्थाय्यपगमः इति उभयोः अपि सम्मतम् एवं किञ्चित् श्रद्धाञ्जलित्वेन महताम् आचार्याणां दिवोपयुषां रेवाप्रसादद्विवेदी महोदयानां श्रद्धाञ्जलित्वेन किञ्चिदिव कञ्चन काव्यशास्त्रार्थविषयं भवतां महतां पुरः उपस्थाप्य विरमति अयं जनः ततः प्राक् इदं वक्तव्यं शन्नः शिवो यच्छतात् अनन्तमव्यक्तमचिन्त्यमेकं हरं तमाशाम्बरमम्बराङ्गम् अजं पुराणं प्रणमामि योऽयम् अणोरणीयान् महतो महीयान् सर्वेभ्यः समुपस्थितेभ्यः विद्वद्भ्यः छात्रेभ्यः सुहृद्भ्यश्च प्रणामाः।